सर्वेभ्यो स्वागतम्। अद्य वयं चर्चां करिष्यामः एकं महत्त्वपूर्णं विषयस्य उपरि। तत् भवति संस्कृतस्य महत्त्वपूर्णानि रचनानि। तेषां मध्ये ये रचनाकाराः सन्ति ते यथा कालिदासः, पुनः भर्तृहरिः, दण्डी एवमेव बहवः सन्ति। अहम् एतत्तु हिन्दीभाषायां वर्तते। अहं सरलसंस्कृतमाध्यमेन भवतां सम्मुखे प्रस्तावनारूपेण एव आनेतुम् इच्छां प्रकटयामि। तर्हि एतस्य विषयस्य प्रश्नाः भवतां सर्वेषां परीक्षायाम् आगमिष्यति इति अहं मन्ये। तर्हि प्रथमतः वर्तन्ते महाकवि कालिदासः। वयं सर्वे संस्कृतस्य छात्राः खलु। तर्हि किञ्चित् सरलसंस्कृतमाध्यमेन वयं पठितुं चेष्टां करिष्यामः। किं वर्तते महाकवि कालिदासः? एषा कक्षा सम्पूर्णरूपेण मुख्या भविष्यति, प्रमुखं भविष्यति। पश्यतु महाकवि कालिदासः। तर्हि कालिदासस्य रचनानि यथा भवन्तः जानन्ति। इदानीं पुनः चर्चां करोमि। अभिज्ञानशाकुन्तलं, रघुवंशं, मेघदूतं, मालविकाग्निमित्रं, विक्रमोर्वशीयं, कुमारसम्भवं, ऋतुसंहारः इति 7 रचनानि सन्ति महाकवि कालिदासस्य। ध्यानेन एव शृण्वन्तु, ध्यानेन एव मस्तिष्के एतस्य स्थापना कुर्वन्तु इति अहं निवेदयामि। एतस्य उपरि प्रश्नाः आगमिष्यन्ति परीक्षायां। सर्वेषां संस्कृतस्य परीक्षायाम् एतस्य उपरि निर्दिष्टरूपेण प्रश्नाः आगमिष्यन्ति। पुनः कस्यां प्रति गमिष्यामः? भर्तृहरिः। शतकत्रयं भवन्तः जानन्ति। किं? नीतिशतकं, शृङ्गारशतकं, वैराग्यशतकं। महाकवि कालिदासस्य 7 रचनानि सन्ति। भर्तृहरेः नीतिशतकं, शृङ्गारशतकं, वैराग्यशतकम् इति 3 शतकं वर्तते। अहं यत् वदामि तद् सरलसंस्कृतरूपेण इति अहं मन्ये। किञ्चित् सरलसंस्कृत एव यदि वयं सर्वदैव संस्कृतभाषामाध्यमेन अस्माकं भावना प्रकाशः करिष्यामः, तदर्थं तदैव अस्माकं मुखे, अस्माकं व्यवहारे च संस्कृतम् आगमिष्यति। पुनः किं वर्तते? भवभूतिः। रचना किं? रचना का? मालतीमाधवं, महावीरचरितम्, उत्तररामचरितं प्रमुखरचनानि। अस्तु, मालतीमाधवं, महावीरचरितम्, उत्तररामचरितं। मालतीमाधवः, क्षम्यतां, माधव इति पुंसि वर्तते। महावीरचरितं, पुनः उत्तररामचरितं। पुनः गमिष्यामः भर्तृहरिः, वाक्पदीयं, त्रिपादी। एतस्य ब्लू प्रिण्ट् इति भवन्तः जानन्ति खलु। एतस्य ब्लू प्रिण्ट् मस्तिष्के एव भवन्तः स्थापयतु। भर्तृहरिः, वाक्पदीयं, त्रिपादी। पुनः अत्र वर्तते भट्टी।
बाणभट्टः भट् इति उच्यते वा? किञ्चित् मम एव मस्तिष्के अपि द्वन्द्वः जायते। भवन्तः पश्यतु, भट्टी भट्टी काव्य, भट्टी किं रचितवान्? भट्टी काव्यं। पुनः हर्षवर्धनः, रत्नावली, प्रियदर्शिका, नागानन्द। अस्तु, पुनः बाणभट्टः। तर्हि इदानीं एतस्य द्वन्द्वस्य परिष्कारः जातः। बाणभट्टः किं रचितवान्? प्रमुखं द्वयं कादम्बरी हर्षचरितं। बाणभट्टस्य रचनाद्वयं कादम्बरी हर्षचरितं। यत् यत् परीक्षायाम् आगमिष्यति तस्मिन्नेव उपरि अहं चर्चां करोमि। पुनः वरदराजमहोदयः सारसिद्धान्तकौमुदी, लघुसिद्धान्तकौमुदी, मध्यसिद्धान्तकौमुदी प्रमुखं वर्तते। सारसिद्धान्तकौमुदी, लघुसिद्धान्तकौमुदी, मध्यसिद्धान्तकौमुदी, वरदराजमहोदयः। पुनः किम् आगमिष्यति? भट्टोजी दीक्षितः। पश्यतु, अत्र सिद्धान्तकौमुदीं पुनः व्याकरणसिद्धान्तकौमुदी। परीक्षायां यदि प्रश्नः आगमिष्यति, लघुसिद्धान्तकौमुदी इति पुस्तकस्य, इति ग्रन्थस्य रचनाकारः कः? यदि विकल्पाः तत्र वर्तते, वरदराजः पुनः भट्टोजी दीक्षितः, भवन्तः सर्वे वरदराजः इति आप्शन् मध्ये यदि निर्णयं करिष्यन्ति तर्हि एतस्य निर्णयः सकारात्मकमेव वर्तते, भविष्यति। सिद्धान्तकौमुदी तथा च व्याकरणसिद्धान्तकौमुद्यां द्वयोः रचनाकारः भट्टोजी दीक्षितः। व्याकरणसिद्धान्तकौमुदी यत् वर्तते तदेव सिद्धान्तकौमुदी, परन्तु सारसिद्धान्तकौमुदी, लघुसिद्धान्तकौमुदी, पुनः मध्यसिद्धान्तकौमुदी इति वरदराजः। पुनः आगमिष्यन्ति कः? जयदेवः। प्रमुखं वर्तन्ते। एते सर्वे प्रमुखाः सन्ति। जयदेवस्य किं गीतगोविन्दं, पुनः रतिमञ्जरी प्रमुखं वर्तते। अस्तु, पुनः अश्वघोषः, बुधचरितं, सौन्दरानन्दः। सौन्दरानन्दस्य प्रश्नः पूर्वे एव परीक्षायां बहुपरीक्षायाम् एव आगतवान्। तर्हि एतस्य मस्तिष्के स्थापयतु। अश्वघोषः, बुद्धचरितं, सौन्दरानन्दः। पुनः किं? विशाखादत्तः। विशाखादत्तस्य रचना मुद्राराक्षसः, पुनः देवी चन्द्रगुप्तम्। विशाखादत्तः का रचना वर्तते? विशाखादत्तस्य मुद्राराक्षसः, देवी चन्द्रगुप्तम् एव। पुनः कः आगमिष्यन्ति? राजशेखरः। यस्मिन्नेव क्रमे वर्तते तस्मिन्नेव क्रमे मस्तिष्के स्थापयतु। राजशेखरः का रचना? राजशेखरस्य महोदयस्य काव्यमीमांसा, पुनः कर्पूरमञ्जरी। काव्यमीमांसा, कर्पूरमञ्जरी। किरातार्जुनीयं पश्यतु, भारवेः किरातार्जुनीयं, शिशुपालवधं माघः, पुनः रामायणं महर्षि वाल्मीकि, मृच्छकटिकं शूद्रकः, स्वप्नवासवदत्तं भासः। एतस्य स्क्रीन्शाट् एव नयतु इति अहं वदामि। तिष्ठामि किञ्चित् समयः अत्र। एतस्य स्क्रीन्शाट् एव नयतु। किरातार्जुनीयं, भारवी, शिशुपालवधं माघः, रामायणं महर्षि वाल्मीकि, मृच्छकटिकं शूद्रकः, स्वप्नवासवदत्तं भासः। अस्तु, पुनः कामसूत्रं वात्सायनः आगमिष्यति। एवं न केवलम् अहं वा सर्वे यत् चिन्तयति तदैव आगमिष्यति न, एतस्यापि प्रश्नाः आगमिष्यन्ति। किमपि भविष्यति।
सर्वेषाम् अध्ययनं कुर्वन्तु, तत्र यत् किमपि प्रश्नाः वर्तते तदैव अस्माकम् उत्तरं भविष्यति। तर्हि कामसूत्रं वत्सायनः। अर्थशास्त्रं चाणक्य भवन्तः जानन्ति। चाणक्यस्य अपरं नामानि सन्ति कौटिल्यः, विष्णुगुप्तः। कौटिल्यं विष्णुगुप्तः, चाणक्यः कौटिल्यं विष्णुगुप्तः। पुनः नाट्यशास्त्रस्य भरतमुनिः। वार्तिककारः कः? कात्यायनः। भवन्तः सर्वे जानन्ति। एतस्य अत्र उदाहरणमेव न भवति चेत् चिन्ता अपि नास्ति। वार्तिककारः कात्यायनः। पुनः अष्टाध्यायी पाणिनिः। पुनः भवन्तः सर्वे जानन्ति पाणिनि, कात्यायन, पुनः पतञ्जलि भाष्यकारः। वार्तिककारः, व्याकरणकारः, पुनः भाष्यकारः। अष्टाध्यायी पाणिनि, राजोत्तरङ्गिणी, कल्हण महोदयस्य बहूनि रचनानि सन्ति। तेषां मध्ये राजोत्तरङ्गिणी प्रमुख एव वर्तते, परीक्षायाम् आगमिष्यन्ति। कल्हणस्य राजोत्तरङ्गिणी, दशकुमारचरितं, दण्डिनः। अस्तु, पुनः महाभाष्य अहम् उक्तवती। महाभाष्य पतञ्जलेः। प्रसादम् एतस्य किञ्चित् मार्क् एव कुर्वन्तु। एतस्य नूतनता अत्र दृश्यते। विठ्ठल, एवं वा? विठ्ठल, प्रसादं विठ्ठल। बोधिनी, क्षम्यतां, तत्त्वबोधिनी, क्षेमेन्द्र वा ज्ञानेन्द्र सरस्वती। नूतनता किञ्चित् दृश्यते। तत्त्वबोधिनी ज्ञानेन्द्र सरस्वती। पुनः शब्दरत्नं भवन्तः सर्वे जानन्ति, हरिदीक्षितमहोदयः। जानन्ति वा? रत्नं कः? हरिदीक्षितः महोदयः। वैयाकरणभूषणसारः कः? कौण्डभट्टः। व्याकरणभूषणसारः कौण्डभट्टः। पुनः सूक्तिरत्नाकरः शेषनारायणः। भाषावृत्तिः पुरुषोत्तम देवः। शब्दानुशासनम् एतस्य मार्क् एव कुर्वन्तु। प्रमुखः वर्तते हेमचन्द्राचार्यः। हेमचन्द्राचार्य, यदि विकल्पाः मध्ये आगमिष्यन्ति एतस्य एव चयनं कुर्वन्तु। राजघोषः वा राजभोषः इति न। हेमचन्द्राचार्यः शब्दानुशासनस्य एतस्य अपरं नाम वर्तते राजभोषः, परन्तु तत्र एव आगमिष्यन्ति हेमचन्द्राचार्यः। पुनः पदमञ्जरी हरदत्तः भवन्तः जानन्ति। प्रक्रियाकौमुदी इति रामचन्द्रस्य। एतस्य किञ्चित् द्वन्द्वः अपि न वर्तते। मुग्धबोधः भोपदेवः। काव्यप्रकाशः मम्मटः। साहित्यदर्पणं विश्वनाथमहोदयः, विश्वनाथकविराजः। महाभारतं महर्षि वेदव्यासः। पुनः अद्यैव 100 पर्यन्तं चर्चां करिष्यामः। महाभारतं वेदव्यासः, केवलम् एतस्य उपरि इदानीमेव चर्चां करिष्यामः। 100 इति प्रश्नानि। महाभारतं वेदव्यासः। सत्सारिका एव वा? सत्सकारिका सूत्रं नागार्जुनं। पुनः महाविभाषाशास्त्रं वसुमित्रं। सूर्यसिद्धान्तम् आर्यभट्टः भवन्तः जानन्ति, अहमेव जानामि। बृहत्संहिता वराहमिहिरः। पञ्चतन्त्रं भवन्तः सर्वे बाल्यकाले दृष्टवन्तः, आं न वा? पञ्चतन्त्रं पण्डित विष्णुशर्मा। पुनः कथाचरित सागर सोमदेवः। अभिधमकोशः, एतस्य किञ्चित्
स्क्रीन्शाट् नयतु अथवा उत्तरपुस्तिकायामपि एतस्य रचना कुर्वन्तु। एतस्य एकं पङ्क्त्यां कवेः नामानि पुनः एकं पङ्क्त्यां स्वीकृत्य एतस्य रचनानां नामानि। अभिधमकोशः वसुबन्धु रावणबद्धः भटी। पुनः विक्रमाङ्क देवचरित बिल्हणः। भवन्तः जानन्ति वा? अहं तु जानामि। वासवदत्ता सुबन्धु। केवल वासवदत्ता अस्तु सुबन्धु। पृथ्वीराज विजयः जयानकः। नवसः साङ्कचरितं पद्मगुप्तः। एतस्य एव यत् यत् प्रमुखानि वर्तन्ते तदैव उपरि अहं प्रमुखं ध्यानं ददामि। भवन्तः अपि देयम् इति अहं प्रार्थयामि। बृहत्कथामञ्जरी क्षेमेन्द्रः। नैषधीयचरितं श्रीहर्षः। कुमारपालचरितं हेमचन्द्रः। गीतगोविन्दजयदेवः। पृथ्वीराजराशो चन्दवरदायी। एवमेव एतस्य यथा बृहत्कथामञ्जरी क्षेमेन्द्रः, नैषधीयचरितं श्रीहर्षः, कुमारपालचरितं हेमचन्द्रः, एतस्य पायिण्ट् कुर्वन्तु। पुनः आगच्छति रासमाला सोमेश्वरः। गौडवः वाक्पतिराजः। रामचरितं सन्ध्याकरनन्दी। यत् यत् नूतनम् आगमिष्यति तस्य उपरि किञ्चित् अधिकं ध्यानं प्रदेयम्। अस्तु। ततः परम् आगमिष्यति अत्र आगच्छति द्वयाश्रयकाव्य हेमचन्द्रः। पुनः आगमिष्यति किं लघुशब्देन्दुशेखरः, बृहत्शब्देन्दुशेखरः, परिभाषेन्दुशेखरः, नागेशभट्टः। प्रमुखः वर्तते तत् लघुशब्देन्दुशेखरः, बृहत्शब्देन्दुशेखरः, परिभाषेन्दुशेखरः इति नागेशभट्टः। पुनः वैयाकरणसिद्धान्तमञ्जूषा। एतस्य विषयस्य सर्वे व्याकरण यत् आचार्यं मध्ये पठन्ति इदानीं पुनः पठितवन्तः ते जानन्ति। लघुशब्देन्दुशेखरः, बृहत्शब्देन्दुशेखरः, परिभाषेन्दुशेखरः, तस्य अध्ययनं ते कुर्वन्ति व्याकरण आचार्यमध्ये। वैयाकरणसिद्धान्तमञ्जूषा, वैयाकरणसिद्धान्तलघुमञ्जूषा, वैयाकरणसिद्धान्त परमलघुमञ्जूषा इति नागेशभट्टमहोदयस्य। अस्तु। पुनः इदानीमेव चर्चां न करिष्यामि। अस्मिन् परे यत् अस्ति यत् वर्तते तत् अग्रिमकक्षायां चर्चां करिष्यामः। अत्र न वर्तते तस्य द्वितीयः PDF मध्ये अस्ति। तर्हि एतस्य ध्यानं प्रमुखं वर्तते, प्रमुखं देयम् अत्र ध्यानम्। एतस्य वीडियोस्य सेव् कुर्वन्तु, वीडियो इत्यस्य सेव् कुर्वन्तु। अन्यथा किञ्चित् उत्तरपुस्तिकायामपि लिखन्तु इति अहं किं वदामि, किञ्चित् कुर्वन्तु इति। एतस्य प्रश्नाः परीक्षायां मध्ये आगमिष्यति। अस्तु। पुनः मिलामः। जयतु संस्कृतं, जयतु भारतम्।